ओम श्री गणेशाय नमः। अथ श्री शनिवज्र पंजर कवच विनियोगः। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुभ छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। अथ ध्यान नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृण्वन्मऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री शनिरक्षास्तोत्रम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तवमुत्तमं विनियोगः। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुतिं घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलयुतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। श्री शनिमङ्गलस्तोत्रम्। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्टकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः
कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनम्। पूजां चैव न जानामि, क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। यत पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजनमस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिरक्षास्तोत्रम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुतिं। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलयुतं। सुखी पुत्री चिरायुश्च
स भवेन्नात्र संशयः। श्रीशनिमङ्गलस्तोत्र। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्टकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः। स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। यत पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजनमस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिरक्षास्तोत्र। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तवमुत्तमं विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुतिं। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु।
स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्याम्येतां पठे नित्यं सौरेर्नामार्बलयुतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिमङ्गलस्तोत्र मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्टकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत पूजितं मया देव परिपूर्णं तदस्तु मे कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् ॐ अनया पूजया शनैश्चरः प्रीयताम् ॐ मन्दाय नमः ॐ घटनाथाय नमः ॐ शनैश्चराय नमः ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिरक्षास्तोत्रम् श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं विनियोगः
ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुतिं घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्याम्येतां पठे नित्यं सौरेर्नामार्बलयुतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिमङ्गलस्तोत्र मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्टकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः ॐ घटनाथाय नमः ॐ शनैश्चराय नमः। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृण्वन्मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्ट
अष्टमजनमस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिरक्ष्यास्तोत्र। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तमुत्तमं विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुतिं घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरिर्नामार्बलयुतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिमङ्गलस्तोत्र। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्टकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः
व्ययजनम द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजनमस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिरक्ष्यास्तोत्रम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतो वतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलयुतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिमङ्गलस्तोत्रम्। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्टकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः।